ॐ श्री गणेशाय नमः। श्रीहरि ध्यान अष्टकम्। वन्दे कान्ततनुं प्रशान्तवदनं, वन्दे सुचक्रेक्षणं, वन्दे मेघनिभं महाम्बुजकरं, वन्दे पदालक्तकम्, वन्दे कोटुरविद्युत्तिधृतिहरं, वन्दे सुवर्णान्वितं, वन्दे नीलकलेवरं स्मितहंसं, वन्दे सदा श्रीहरिं, वन्दे श्रोणितटे सुपीतवसनं, वन्दे महाकौस्तुभं, वन्दे शीर्षपटे सुरमे मुकुटं, वन्दे लस्नमौक्तिकं, वन्दे कङ्कणराजितं करयुगे, वन्दे दीभूषोज्ज्वलं, वन्दे सुन्दरभालभागतिलकं, वन्दे सदा श्रीहरिं, वन्दे चक्रकरं करीकमलिनं, वन्दे गदाधारिणं, वन्दे शङ्खधरं समन्तककरं, वन्दे विलासालयं, वन्दे सागरकन्यकापतिमणिं, वन्दे जगत्स्वामिनं, वन्दे सत्वयं विहङ्गमनं, वन्दे सदा श्रीहरिं, वन्दे विश्वपतिं सुरेश्वरपतिं, वन्दे धरित्रीपतिं, वन्दे लोकपतिं सुदर्शनपतिं, वन्दे मराणामपतिं, वन्दे शङ्खपतिं गदावरपतिं, वन्दे ग्रहाणामपतिं, वन्दे ताक्ष्रपतिं चतुर्युगपतिं, वन्दे सदा श्रीहरिं, वन्दे ब्रह्मपतिं महेश्वरपतिं, वन्देऽखिलानामपतिं, वन्दे शाङ्ग्रपतिं विकर्तनपतिं, वन्दे प्रजानामपतिं, वन्दे यज्ञपतिं च कौस्तुभपतिं, वन्दे मुनीनामपतिं, वन्दे भक्तपतिं भवार्णवपतिं, वन्दे सदा श्रीहरिं, वन्दे सर्वगुणीश्वरं सुरवरं, वन्दे त्रिलोकीश्वरं, वन्दे पापविघातकं विपुहरं, वन्दे शुभायतनं, वन्दे साधुपतिं चराचरपतिं, वन्दे जनानां पतिं, वन्दे गोलकधामनाथमनीशं, वन्दे सदा श्रीहरिं, वन्दे श्रीजगदीश्वरं क्षितिधरं, वन्दे च धर्मद्रुमं, वन्दे दैत्यनिसूदनं कलिहरं, वन्दे कृपाकारकं, वन्दे कालकरालदण्डदहकं, वन्दे सुमुक्तिप्रदं, वन्दे सर्वसुखास्पदं सुरगुरुं, वन्दे सदा श्रीहरिं, वन्दे न्यायशोधिपं दुरितहं, वन्दे दयादायकं, वन्दे जन्महरं कुनीतिदमनं, वन्दे सुकामप्रदं, वन्दे भक्तविनोदनं मुनिनुतं, वन्दे प्रजारञ्जकं, वन्दे सनाथपतिं दर्दनरपतिं, वन्दे सदा श्रीहरिं। श्रीनारायणकवचं राजोवाच। यया गुप्तः सहस्राक्षः स्वाहा निपुसैनिकान् क्रीडन्नीव विनिर्जयते
त्रिलोक्या बुभुजे श्रियम्। भगवन्स्तनं ममाख्याहि वर्म नारायणात्मकं, यथा तथा येन शत्रुन् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्तवाष्ट्रो महीन्द्रायेऽनुपृच्छति। नारायणाख्यं वरमाह तदिहैकं नः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्ये सपवित्र उदन्मुखः। कृतस्वाङ्करन्यासो मन्त्रभ्यां वाक्यतः शुचिः। नारायणमयं वर्म सन्नहयेद्भे आगते। पात्यो जाननोरुर्वो रुद्रे हृत्तधोरसि। मुखे शीर्षयानुपूर्व्या दोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययं थापीव। कर्णयासं ततः कुर्यात् द्वादशाक्षरविद्यया। प्रणवाद्यकारान्त मङ्गुलेङ्गुष्ठ पर्वसु। न्यसेत्थृत्यम् ओङ्कारं विकारमनुमूर्धनि। शकारं तु भ्रुवोर्मध्ये अणकारं शिखया दिशेत्। विकारं नेत्रयोर्युञ्जान् नकारं सर्वसन्धिषु। मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेत् बुधः। सविसर्गं फलन्तं तत् सर्वदिक्षु विनिर्दिशेत्। आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिर्भियुतम्। विद्या तेजस्तपोमूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्वृद्धध्यानमं सर्वरक्षयां न्यस्ताङ्घ्रिपद्मं पद्मेन्द्रपृष्ठे। दरारिचर्मारसिगदेषु चाप पाषाण्डधानो अष्टगुणो अष्टबाहुः। जलेषु मां रक्षतु मत्स्यमूर्ति यार्दो गणेभ्यो वरुणस्य पाशात्। स्थलेषु मायावटुवामनो व्यात् त्रिविक्रमः खेवतु विश्वरूपः। दुर्गेषु वट्व्याजिमुखादिषु प्रभुः पायान्नरसिंहो सुरयुद्धपारिः। विमुञ्चतो यस्य महाट्टहासं दिशो विनेतुर्नर्यपन्तश्च गर्भः। रक्षत्वसो माध्वनियज्ञकल्पः स्वदंष्ट्रयानीतधरोवरः। रामोद्रिकूटेष्वत्थ विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान्। मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हासात्। दतस्तु योगाथ योगनाथः पायात् गुणेशः कपिलः करं बन्धात्। सनत्कुमारोऽवतु कामदेव दधत्यशीर्षा मां पथि देवहेलनात्। देवर्षिवर्यः पुरुषार्चनान्त्रात् कूर्मों हरिर्मां निर्यादशेषात्। धन्वन्त्री भगवान् पात्वपथ्यात् द्वन्द्वाद्भयदृष्भो निर्जितात्मा। यज्ञश्च लोकाद्वाचनान्तात् वलोकनात् क्रोधवशादहीन्द्रः। द्ववेप्यानो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात्। कल्कीः कले कालमलात् प्रपातु धर्मावनायुरुकृतावतारः। मां केशवो गत्या प्रात्रवर्यात् गोविन्द आसङ्गमात् वेणुः।
नारायणः प्रहनः उदात्तशक्तिर्धनन्दिने विष्णुरिन्द्रपाणिः देवोपराणे मधुहोग्रधन्वा सायं त्रिधामावतु माधवो माम् दोषे ऋषिकेशे उदार्तरात्रे निशिथे कोक्तु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्युष ईशो सिद्धरो जनार्दनः दामोदरो व्यादन् सन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तान्नतिग्मे नेमि भ्रमत्समन्तात् भगवत् प्रत्युक्तम् दन्धक्ति दन्धक्तरी सैन्यमाशु कक्षं यथा वात्सखो हुताशः गदेशनि स्पर्शन् विस्फुलिङ्गे निष्पिण्डे निष्पिण्डे जित्प्रयासि कूशमाण्डवनायकयक्षरक्षो भूतग्रहांश्चूर्णये चूर्णयारि त्वमयातु धानप्रमत्प्रेतमात्री पिशाचविप्रग्रह घोरदृष्टि दरेन्द्रविद्रावये कृष्णपूरितो भीमस्वनोरे हृदयानि कम्पयन् त्वं तिक्तधारासि विरारिसैन्ये मीशप्रयुक्तमं छिन्दि छिन्दि चक्षुंच चर्मञ्च चन्द्रछाते द्विषामघोनां हरपापचक्षुषाम् यन्नोभ्यं कृभ्यो भूत्केतुभ्यो निर्भय एव च सरीसर्पेभ्यो दृष्टिभ्यो भूतेभ्यो होभ्यः एव च सर्वान्वितानि भगवान् नामरूपास्त्रकीर्तनात् प्रयान्तु संशयं सद्यो येनः श्रेयः प्रदीपकः गरुडो भगवान् स्तोत्रस्तोभश्च छन्दोमयः प्रभुः रक्षत्वशेषकृच्छैर्भ्यो विश्वक्सेनः स्वनामभिः सर्वापतिभ्यो हरेर्नामरूपयानाद्युधानिनः बुद्धीन्द्रियमनः प्राणान् पातु पार्षदभूषणः यथा हि भगवानेव वस्तुतः सज्जयत् सत्यनानेन नः सर्वे यान्तु नाशम् उपद्रवः यथैकात्म्यानुभावानं विकल्परहितः स्वयं भूषणायुद्धलिङ्घाय धत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः सर्वरूपर्णः सदा सर्वत्र सर्वज्ञः विदुक्षु दिक्षुर्धर्मान्तः समन्ता दन्तर्बहिर्भगवान् नरसिंहः प्रहापय लोकभयं स्वनेन स्वतेजसा ग्रस्त समस्ततेजः मखवलीनदमाख्यातं वर्मनारायण आत्मकम् विचिष्य स्वयं सजायेन दंशितो सूर्योत्थपान् एतद्धार्यमाणस्तु यं यं पश्यति चक्षुषा पदावासंसृशितस्य सात्वसात्स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धार्यतो भवेत् राजतस्योग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धार्यन् द्विजः योगधारणया स्वाङ्गं जहो स मरुध्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययो चित्ररथः स्त्रीभिवर्तो यत्र द्विजक्षया गगनान्यपतत्सद्यः सविमान्यो हवक्षिरः सवाल्खिल्यवचनादात् स्थिनाद्या विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वनं वगात्
श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चाकृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात्। एतां विद्यामधिगतो विश्वरूपाच्छत्क्रतुः त्रैलोक्यलक्ष्मीं बुभुक्षे विनिर्जित्य मृधेश्वराम्। अथ श्रीहरिशरणाष्टकम्। ध्येयं वदन्ति शिवमेव हि केचिदन्य शक्तिं गणेशं परेतु दिवाकरं वै रूपैस्तुतैरपि विभासि यतस्त्वमेकस्तस्मात्तमेव शरणं मम शङ्खपाणे। न सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा सन्तृष्यते न किल कोऽपि सहायको मे तस्मात्तमेव शरणं मम शङ्खपाणे। नोपासिता मदं पास्य मया महान्तस्तीर्थानि चास्तिकधिया नहि सेवितानि देवार्चनं च विधिवन् कृतं कदापि तस्मात्तमेव शरणं मम शङ्खपाणे। दुर्वासनामं सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति सञ्जीवनं च परहस्तगतं सदैव तस्मात्तमेव शरणं मम शङ्खपाणे। पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वाखिलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात् त्वमेव शरणं मम शङ्खपाणे। दुःखं जराजननं विविधाश्च रोगाः काकश्वसूकरजनिर्निर्णय च पातिः त्वद्विस्मृतिः फलमिदं विततं हि लोके तस्मात् त्वमेवं शरणं मम शङ्खपाणे। नीचोऽपि पापबलितोऽपि विनिन्दतोऽपि ब्रूयात् वाहमीति अस्तु किलैकवारम् तं यच्छसीष निजलोकमिति व्रतं ते तस्मात् त्वमेव शरणं मम शङ्खपाणे। वेदेषु धर्मवचनेषु तथा गमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात् त्वमेव शरणं मम शङ्खपाणे। इति श्रीहरिशरणाष्टकं सम्पूर्णम्। श्रीहनुमदष्टकम्। वीरत्वमादिथरविं तं सा त्रिलोकी व्याप्ता भयं तदिह कोऽपि न हतुर्मीशः देवैस्तुतस्तवमुच्चय निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम्। भ्रातुर्भयादवसदत्र वीरकपीशः शापान्मुनेरघुवरं प्रतिवीक्षमाणः आनीय त्वं करोः प्रभुमार्तिहीनं जानाति को न भुवि सङ्कटमोचनं त्वाम्। विज्ञापयन जनकजास्थितिमीशवर्यं सीताविमार्गणपरस्य कपिर्गणस्य प्राणानररक्षित समुद्रतटस्थितस्य
जानाति को न भुवि सङ्कटमोचनं त्वाम् शोकान्वितां जनकजां कृतवान् शोकाम् मुद्रां समर्पये रघुनन्दन नामयुक्ताम् हत्वा रिपुनरिपुरं हुतवान् कृशानो जानाति को न भुवि सङ्कटमोचनं त्वाम् श्रीलक्ष्मणा निहतवान् युधि मेघनादो द्रोणाचलं त्वमदुपाटय औषधार्थम् आनीय त्वं विहितवान् सुमन्त्रमाशु जानाति को न भुवि सङ्कटमोचनं त्वाम् युद्धे दशासे विहिते किल्लनागपाशैर्बद्धां विलोकय पृतनां मुमुहे खरारिः आनीये नागभुजमाशु निवारिताभिर्जानाति को न भुवि सङ्कटमोचनं त्वाम् भ्रात्रान्वितं रघुवरं त्वहि लोकमेत्य देव्यै प्रदातु मनसं त्वहि रावणं त्वाम् सैन्यान्वितं निहतवान् नीलात्मजं द्राक जानाति को न भुवि सङ्कटमोचनं त्वम् वीरत्वया हि विहितं सुरसर्वकार्यम् मत्सङ्कटं किमिहि यत् वैकनाहार्यम् एतद् विचारे हरसङ्कटमाशु मे त्वम् जानाति को न भुवि सङ्कटमोचनं त्वाम् रक्तवर्णो महाकायो रक्तलाङ्गुलवाञ्छुचीः हनुमान् दुष्टदलनः सदा विजयतीतराम् हनुमत अष्टकम् एतदनुत्तमं सुकवि भक्तसुधीतुलसीकृतं कपिलदेवबुधानुकृतं तथा सुरगिराभयदं सकलार्थदम्।